प्राज्ञो हि प्रकरणात् चेन्न प्राज्ञो हि प्रकरणात् वदतीति चेत् न प्राज्ञो हि प्रकरणात् इति। ज्ञेयत्व अवचनाच्च इति सूत्रम्। तस्मिन् सूत्रे यदि तन्त्रसिद्धम् अव्यक्तम् अत्र श्रुतिः यदि विवक्षति तर्हि ज्ञेयत्वं तस्य तेन उच्येत। व्यक्ताव्यक्तज्ञविज्ञानात् मोक्षः इति सांख्यानां सिद्धान्तः। अव्यक्तस्य ज्ञेयत्वम् उच्येत, परन्तु अस्यां श्रुतौ अव्यक्तस्य ज्ञेयत्वं नोक्तम् इति पूर्वपक्षः इति सिद्धान्तः। तत्र पूर्वपक्षी वदति इति चेत् अनन्तरमेव वदति, पश्यतु इति। ज्ञेयत्वम् अनन्तरमेव इयं श्रुतिः वदति। कुत्र? अशब्दवस्त्वरिशमरूपमव्ययम् तथा रसं नित्यमगन्धवच्च यत् अनाद्यनन्तं महतः परं ध्रुवं निचाय्यतं मृत्युमुखात् प्रमुच्यते इति। अशब्दमस्पर्शमरूपमव्ययम् इति श्रुत्या निचाय्यतं मृत्युमुखात् प्रमुच्यते इति अन्तेन वाक्येन किमुच्यते? अव्यक्तस्य ज्ञेयत्वम् उच्यते इति पूर्वपक्षी वदति। तत्र समाधानं प्राज्ञो हि प्रकरणात्। तत्र प्राज्ञः हि उच्यते, प्रकरणं हि प्राज्ञस्य भवति। प्राज्ञो नाम परमात्मा एवम् उच्यते। अशब्दम् प्राकृतशब्दरहितम् अस्पर्शम् प्राकृतस्पर्शरहितम् अरूपम् अव्ययम् नाशरहितम् अरसम् नित्यम् अगन्धवत् इत्यनेन प्राकृत शब्दादयः निषिध्यन्ते ब्रह्मणि। नित्यत्वम् अव्ययत्वं च उच्यते। अनाद्यनन्तं महतः परम् इत्यत्र अनाद्यनन्तम् इत्यस्ति। तत्र महतः परत्वम् इत्यत्र पूर्वं बुद्धेरात्मा महान् परः इत्युक्तम्। तत्र महच्छब्देन आत्मा विशेषितः। अत्रापि महतः परम् इत्यनेन जीवात् परं ब्रह्म उच्यते। ध्रुवम् अचलम् तादृशं तत् ब्रह्म निचाय्य ध्यात्वा मृत्युमुखात् प्रमुच्यते। मृत्युमुखात् सः उपासकः प्रमुच्यते इत्यर्थः। तथैव अत्र व्याख्याति प्राज्ञः परमपुरुष एव हि अत्र श्लोके निचाय्यत्वेन प्रतिपाद्यते। विज्ञानसारथिर्यस्तु मनःप्रग्रहवान् नरः सोऽध्वनः परमाप्नोति तद्विष्णोः परमं पदमिति परमात्मा हि प्रकृतः। एष सर्वेषु भूतेषु गूढोत्तमा न प्रकाशते दृश्यते त्वग्र्यया बुद्ध्या सूक्ष्मया सूक्ष्मदर्शिभिः इति च प्राज्ञस्यैव प्रकृतत्वात् प्राज्ञः एव तत्र प्रस्तुतः। अतः प्राज्ञं प्रस्तूय अशब्दमस्पर्शमरूपमव्ययम् इति या श्रुतिः वर्तते सा श्रुतिः अव्यक्तपरा इति कथं वक्तुं शक्यते? प्राज्ञपरैव। पुरुषान्नपरं किञ्चित् सा काष्ठा सा परागतिः इति श्रुत्या पंचविंशः यः
चैतन्य रूप पुरुषः तदन्य प्रतिषेध क्रियते इति पूर्वपक्षी। तंत्र सिद्धः पंचविंशः यः पुरुषः तदन्य प्रतिषेध क्रियते इति पूर्वपक्षिणा उक्तम्। तत्र उच्यते पुरुषान्न परं किंचित् इति न पंचविंशक पुरुषातिरिक्त तत्त्वनिषेधः, पंचविंशक पुरुषातिरिक्त तत्त्वस्य निषेधः तत्र न क्रियते। अतएव यदि इदं प्रकरणं परमात्मनः वर्तते इति कृत्वा पुरुषान्न परं किंचित् इत्यत्र घोषयत्वेन वस्तुतः यः पुरुषः पूर्वमेवाहमिहासमिति तत्पुरुषस्य पुरुषत्वम् इति कथितः पुरुषोत्तमः एव उच्यते। तस्मात् परं किंचित् नास्ति इत्येव अर्थः। परमपुरुषस्य अशब्दत्वादयः धर्माः यत् अद्रेष्यम् अग्राह्यम् इत्यादि श्रुतिप्रसिद्धाः। परमपुरुषस्य अशब्दत्वादयः शब्दरहितत्वादयः धर्माः अद्रेष्यम् अग्राह्यम् इति श्रुतिप्रसिद्धाः इति उक्तम्। अद्रेष्यम् अग्राह्यम् इत्यनेन किम् उक्तम्? अद्रेष्यम् इत्यनेन तत्र प्रत्यक्षादि अगोचरम्। अग्राह्यम् अद्रेष्यम् इत्यनेन ज्ञानेन्द्रिय अगोचरत्वम् उक्तम्। अग्राह्यत्वं नाम पाण्यादि अग्राह्यत्वम् इति व्याख्यानं कृतम्। तेन अशब्दत्वादिकं कथं लभ्यते इति चेत् परमपुरुषस्य शब्दादयः यतः नास्ति, परमपुरुषस्य शब्दादयः यतः नास्ति, अतः तस्य अद्रेश्यत्वादिकं भवति। महतः परमित्यपि बुद्धेरात्मा महान् परः इति पूर्वपुरुषादि जीवात्मनः परत्वेन उच्यते इति। त्रयाणामेव च उपन्यासः प्रश्नश्च इति सूत्रम्। अस्मिन् प्रकरणे हि उपाय उपेय उपेतॄणां त्रयाणामेव च उपन्यासः ज्ञेयत्वेन उपन्यासः तद्विषयश्च प्रश्नोदिच्यते। नान्यस्य अव्यक्तादेः अत्र शाङ्करव्याख्यानम् अन्यादृशं वर्तते। अस्माकं रीत्या त्रयाणाम् इत्यनेन उपायः उपेयः उपेता, उपायः उपासनम्, उपेयः परमात्मा, उपेता जीवात्मा। त्रयाणामेव चैव उपन्यासः प्रश्नश्च। अस्मिन् प्रकरणे हि उपाय उपेय उपेतॄणां त्रयाणामेव चैव उपन्यासः। उपन्यासो नाम ज्ञेयत्वेन उपन्यासः, ज्ञेयत्वेन तद्विषयकः प्रश्नश्च दृश्यते। न अन्यस्य अव्यक्तादेः तन्त्रसिद्धस्य अव्यक्तादेः अत्र प्रश्नः तत्र उपन्यासश्च नास्ति, उपन्यासानां विवरणम्। तथा हि सम्यक् प्रतिपादयति। अस्मिन् प्रकरणे त्रयाणामेव प्रश्नः, त्रयाणामेव उपन्यासः वर्तते इति कथम् इति उपादयति। तत्र उपन्यासः प्रश्नः इति वर्तते। प्रश्नोपन्यासो इति कुतः नास्ति चेत् विवरणं यद् वर्तते, विवरणं तावत् किञ्चित् भवितुमर्हति, प्रश्नः तद्भिन्नविषयको भवितुमर्हति। पञ्चप्रश्नाः समाधेया इत्युक्तौ त्रयः प्रश्नाः समाहिताः यदि भवन्ति तद्वत् तथा हि अत्र प्रकरणं वदति। नचिकेताः मुमुक्षुस्सन् मृत्युना प्रत्ते वरत्रये। प्रत्तं नाम प्रदत्तम् इत्यस्ति किल, तत्र प्रत्तम् इति प्रयोगः। वरत्रयं तेन प्रत्तम्। प्रथमवरेण किं पृष्टवान्?
आत्मनः पुरुषार्थ योग्यतापादिनीम् आत्मनि पितुः सुमनस्कतां प्रतिलभ्य पुरुषार्थ योग्यता तस्य कथं भवति? पुरुषार्थ योग्यता अस्य कथं भवति? अयं तावत् शान्तसङ्कल्पः सुमना यथा स्यादिति पितुः सुमनस्कत्वं पृष्टवान्। किमर्थं सुमनस्कत्वं पृष्टवान् चेत् सुमनस्कत्वं पितुः यदा भवति तदानीमेव पुरुषार्थयोग्यता भवति अस्य। तत्र पिता माता एतेषां तावत् दुःखजननं विधाय कश्चित् पुरुषार्थं कथं प्राप्नोति? अस्य पुरुषार्थयोग्यता कदा भवति? पितुः सुमनस्कत्वं यदि न भवति, पितुः स्वविषये कोपः यदि न शान्तः भवति, तदानीं तस्य पुरुषार्थयोग्यता एव न भवति। लोकेपि अत्यन्तलौकिक उदाहरणम् उच्यते। लोके मातापित्रोः तत्र अन्नदानादिकं न क्रियते, तेषां भोजनादिकं न दीयते। बहिः स्थित्वा 100 जनानां 1000 जनानां अन्नदानं क्रियते इत्यनेन को लाभः? मातापित्रोः सुमनस्कत्वम् असम्पाद्य यत्किमपि क्रियते चेत् तस्य पुरुषार्थयोग्यता न भवति। अतः शान्तसङ्कल्पः सुमना यथा स्यात् वीतमन्युः गौतमो माभिवृत्यो इति प्रथमतः तं वरं पृष्टवान्। अनन्तरं द्वितीयेन वरेण नाचिकेत अग्निः पृष्टः। नाचिकेत अग्निः मोक्षोपायभूतः। मोक्षोपायभूतां नाचिकेताग्निविद्यां द्वितीयेन वरेण पृष्टवान्। सप्तमग्निं स्वर्गमध्येषु मृत्यो प्रब्रूहि तं शब्दधाराय वाक्यं स्वर्गलोका अमृतत्वं भजन्ते एतद्वितीयेन वृणेवरेण इति। तत्र नाचिकेताग्निविद्या मोक्षोपायभूता द्वितीयेन वरेण पृष्टा। सत्वम् अग्निं स्वर्ग्यम् अध्येषि। स्वर्गः नाम मोक्षः। अत्र प्रकरणे स्वर्गशब्देन मोक्षः उक्तः। स्वर्गयोग्यम् अग्निम् अध्येषि। अध्येषि नाम त्वं जानासि इत्यर्थः। प्रब्रूहि हे मृत्यो शब्दधानाय मह्यं तम् अग्निं प्रब्रूहि इति पृष्टवान्। तत्र स्वर्गलोकाः अमृतत्वं भजन्ते एतद्वितीयेन वृणे वरेण इति। तत्र स्वर्गशब्देन परमपुरुषार्थलक्षणः मोक्षः अभिधीयते। तत्र वदति स्वर्गलोकाः अमृतत्वं भजन्ते इति उक्तम्। स्वर्गलोकाः अमृतत्वं भजन्ते इत्यनेन तत्र मरणाभावः उक्तः, मोक्षः तत्र उक्तः। एवञ्च स्वर्गशब्दः परमपुरुषार्थलक्षण मोक्षपर एव इति ज्ञायते। अपि च स्वर्गलोकः नाम स्वर्गः यस्य लोकः, लोकेसे इति लोकः। स्वर्गलोकः स्वर्गः लोकः एषः ते। तत्र स्वर्गलोकाः अमृतत्वं भजन्ते इत्यत्र
स्वर्गलोकः इत्यत्र स्वर्गः लोकः येषान्ते श्रुतप्रकाशिकायामपि इदमेव उक्तम् स्वर्गशब्देन अत्र परमपुरुषार्थलक्षणः मोक्षः अभिधीयते इति तत्र परमपुरुषार्थलक्षणः मोक्षः विधीयते इत्यत्र मोक्षशब्देन मोक्षस्थानम् उच्यते इत्याह टीका तथा च स्वर्गलोकाः इत्यत्र स्वर्गशब्दः मोक्षस्थानपरः एवञ्च इदानीं पश्यन्तु स्वर्गशब्देन अत्र परमपुरुषार्थलक्षणः मोक्षः अभिधीयते स्वर्गशब्देन मोक्षस्थानम् अभिधीयते यतः लोकाः इत्यस्ति किल इति श्रुतप्रकाशिका भवतु यथा कथञ्चित् निर्वाहे सत्यपि स्वर्गशब्दः तत्र इन्द्रादिस्थानपरः नास्ति स्वर्गशब्दः मोक्षपरो वा भवतु मोक्षस्थानरूप श्रीवैकुण्ठपरो वा भवतु यथा अमृतत्वं भजन्ते इत्यस्ति ये तावत् तत्र प्रसिद्धं स्वर्गं गच्छन्ति ते अमृतत्वं न भजन्ते न केवलं तत् क्षयी फल कर्म निंदा दर्शनाच्च इत्युक्तमस्ति शोभावामर्त्यस्य यदन्तकैतत् सर्वेन्द्रियाणां जरयन्ति तेजः अपि सर्वं जीवितमत्वमेव इति निंदा क्रियते नचिकेतसा शोभावामर्त्यस्य यदन्तकैतत् सर्वेन्द्रियाणां जरयन्ति तेजः मर्त्यस्य यद् अन्तक हे अन्तक सर्वेन्द्रियाणां जरयन्ति तेजः तत्र शोभावाः सर्वेन्द्रियाणां तेजः जरयन्ति तेन किम् उक्तमस्ति इदं सर्वमपि अनित्यमिति ज्ञायते क्षयी फल निंदा क्रियते यदि स्वर्गशब्देन प्रसिद्धस्वर्गः स्वीक्रियते शोभावामर्त्यस्य यदन्तकैतत् इति कथमुपद्यते इदं सर्वम् अत्राधिकरणे अस्माभिः चिन्तनीयम् अत्राधिकरणे स्वर्गशब्दः मोक्षपरः इत्युक्तम् तत्र युक्तिः एतावती नोक्ता अत्र उच्यते भाष्यकारैः अत्यन्तं संक्षेपेण अमृतत्वं भजन्ते इति अनन्तरं क्षयी फलकर्म निंदा दर्शनाच्च इति तृणाचिकेतस्त्रिभिरेत्य सन्धिं त्रिकर्मकर्तरति जन्म मृत्यो इति प्रतिवचनमपि वर्तते तृतीयो हेतुः तृणाचिकेतः त्रिभिः एत्य सन्धिं त्रिकर्मकृत् तृणाचिकेतः नाम अयं वावयः पवते इति प्रभृति अनुवाकत्रय अध्यायी एतादृश अनुवाकत्रय अध्यायी तृणाचिकेतः त्रिकर्मकृत् यजन अध्ययन दानकृत् अथवा पाकयज्ञ हविर्यज्ञ सोम संस्था रूप यज्ञत्रय कृत्वा त्रिभिरेत्य सन्धिं त्रिभिः अग्निभिः परमात्म उपासनेन संबंधं एतत् सर्वं टीकायाम् उक्तम् त्रिभिः अग्निभिः हेतुभिः सन्धिं परमात्म उपासनेन संबंधं प्राप्य तरति जन्म मृत्यु जन्म मृत्यु तरति इत्युक्तम् नाचिकेताग्निं यः अनुतिष्ठति तस्य जन्म मृत्यु तरणम् उक्तम् अतः अत्र स्वर्गशब्दः मोक्षपरः एव तृतीयेन वरेण एयं प्रेते विचिकित्सा मनुष्ये अस्ति इत्येके नायमस्ति इति चैके इत्यत्र
तृतीयेन वरेण मोक्षस्वरूपप्रश्नद्वारेण तत्रैव उपेयस्वरूपम् उपेतृस्वरूपम् उपायभूतकर्मानुगृहीत उपासनस्वरूपञ्च पृष्टम्। उपायः कः? कर्मानुगृहीत उपासनस्वरूपम्। कर्मानुगृहीत उपासनस्वरूपम् च पृष्टम्। उपेतृस्वरूपम् उपायभूत कर्मानुगृहीत उपासनस्वरूपम् उपेयस्वरूपञ्च तृतीयेन वरेण पृष्टम्। येयम् प्रेते विचिकित्सा मनुष्ये अस्तीत्येके नायमस्तीति चेके। येयम् प्रेते तत्र मुक्ते सति प्रेतेन मुक्ते सति विचिकित्सा मुक्तिविषयिणी विचिकित्सा अथवा मुक्तविषयिणी इयं विचिकित्सा मनुष्ये वर्तते। कीदृशी विचिकित्सा? विप्रतिपत्ति अस्ति इत्येके नायमस्ति चेके। अयं जीवात्मा अस्ति जीवात्मा नास्ति एवं विचिकित्सा नास्ति। तत्र मोक्षस्वरूपे अस्तित्व नास्तित्व विकल्पः वर्तते। एतद्विद्याम् अनुशिष्टस्त्वयाहं वराणामेष वरस्तृतीयः। एतद्विद्यां त्वया अनुशिष्टः अहं विद्यां वराणाम् एषः वरः तृतीयः इति। एवं मोक्षे पृष्टे तदुपदेशयोग्यतां परीक्ष्य उपदिदेश। एवं मोक्षे पृष्टे सति तदुपदेशयोग्यतां परीक्ष्य तस्य उपदेशयोग्यतां परीक्ष्य अनेन उपदेशः कृतः तं दुर्दर्शं गूढमनुप्रविष्टं गुहाहितं गह्वरेष्ठं पुराणम् अध्यात्मयोगाधिगमेन देवं मत्वा धीरः हर्षशोको जहाति इति। अत्र श्लोके बहवः अंशाः सन्ति। त्रयः अंशाः सन्ति। पश्यन्तु, दुर्दर्शं गूढम् अनुप्रविष्टं गुहाहितं गह्वरेष्ठं पुराणम् इति। अत्र व्याख्यानं पूर्वमेव अस्माभिः कृतमस्ति श्रुतप्रकाशिकायाम्। अत्रापि प्रकरणे कृतमस्ति। गूढम् इत्यत्र दुर्दर्शत्वं कुतः? गुणत्रयतिरोहितत्वात्। अनुप्रविष्टं शरीरानुप्रविष्टं गुहाहितं तत्रापि शरीरेपि हृदयगुहायां स्थितं गह्वरेष्ठं तदन्तर्गते वस्तुनि स्थितं। हृदयगुहायामपि अन्तः वस्तुनि स्थितं। नाम हृदयगुहायाम् अन्तः किं वस्तु अस्ति? जीवः वर्तते। जीवे स्थितम् इत्यर्थः। तं दुर्दर्शं गूढम् इत्यस्य गुणत्रयतिरोहितम् इति वर्णनमत्र कृतम्। अनुप्रविष्टं शरीरानुप्रविष्टं गुहाहितं तत्रापि गह्वरेष्ठं पुराणम्। पुराणं नाम नित्यं प्राचीनमिति। अध्यात्मयोगाधिगमेन देवम्। अत्र व्याख्यानं क्रियते। अध्यात्मयोग अधिगमेन अत्र देवं मत्वा देवं परमात्मानं मत्वा। कथं मत्वा? अध्यात्मयोगाधिगमेन। अध्यात्मम् आत्मसम्बन्धी अध्यात्मम् अध्यात्मयोगः नाम जीवात्मसम्बन्धी योगः ज्ञानयोगः। ज्ञानयोगेन देवं मत्वा परमात्म उपासनं कृत्वा हर्षशोको धीरो जहाति इति। अत्र पश्यतु, अध्यात्मयोगाधिगमेन इत्यनेन जीवविषयक ज्ञानयोगः उक्तः। जीवः उपेता उक्तः। देवं मत्वा इत्यनेन उपासनम् उक्तम्। मत्वा इति उपासनम् उक्तम्। परमात्म उपासनम् उक्तम्। तं दुर्दर्शं गूढमनुप्रविष्टम् इत्यनेन परमात्मा स्वरूपम् उक्तम्। तत्र उपेतृ उपाय अनन्तरम् उपेय
स्वरूपाण्येव अत्र उक्तानि। तत्र वदति मत्वा धीरः हर्षशोकौ जहाति इति निर्दिष्टस्य ब्रह्मोपासनस्य च स्वरूपविशोधनाय पुनः पप्रच्छ। तत्र ब्रह्मोपासनस्वरूपं पुनः भवान् वदतु इति पप्रच्छ। अन्यत्र धर्मादन्यत्र धर्मादन्यत्र अस्माद्गतागतात् अन्यत्र भूताद्भव्याच्च यत्तत् पश्यसि तद्वद इति। अन्यत्र धर्मात् अन्यत्र अधर्मात्, अन्यत्र धर्मात् अन्यत्र अधर्मात् इत्यस्ति। तत्र अन्यत्र धर्मात् अन्यत्र अधर्मात् तत्र धर्मभिन्नः अधर्मभिन्नः इति किल अर्थः। प्रसिद्ध उपाय विलक्षणः प्रसिद्ध उपेय विलक्षणः इति व्याख्यानं कृतमस्ति। धर्म तत्साधन भिन्नः अधर्म तत्साधन भिन्नः इति उक्तं पूर्वम्। अतः उपायविलक्षणत्वं कथं तत्र किम् अन्यत्रेति वैलक्षण्यं विवक्षितं। धर्मः उपायः धर्मादन्यत्र प्रसिद्ध उपाय विलक्षणः इत्यर्थः। अन्यत्र इति तौल् प्रत्ययः अस्ति किल, तौल् प्रत्ययः प्रथमात् अत्र अधर्मः धर्मेतरः, धर्मभिन्नस्तु फलम् उपेयम्, प्रसिद्ध उपेय भिन्नम्। अस्मात् इत्यनेन बुद्धिस्थः साधकः विवक्षितः, उपेता साधकः उपेता। प्रसिद्ध उपेतृ साधक विलक्षणः किल, प्रसिद्ध साधक विलक्षणः। कृताकृतात् इत्यनेन कृताकृतात् उपायाद् विलक्षणः, कृताकृतात् उपेयाद् विलक्षणः, कृताकृतात् अस्मात् साधकपुरुषात् विलक्षणः, कृताकृतात् भूताद् भव्याच्च विलक्षणः। अनन्तरम् अन्योपि अर्थः तत्र उच्यते। एकः अर्थः मया उक्तः वर्तते, प्रसिद्ध उपाय विलक्षणः, प्रसिद्ध उपेय विलक्षणः, उपेतृविलक्षणः, उपेतृविलक्षणः, भूतभव्य विलक्षणः। भूतभव्य विलक्षणः कः? परमात्मा। अत्र वदति ब्रह्मोपासनस्य स्वरूपविशोधनाय पुनः पप्रच्छ इत्यस्ति। अत्र एतत् सर्वं परमात्मविषयकं वर्तते। एतत् सर्वं परमात्मविषयकं वर्तते। तदेव एवं सकल इतर अतीत अनागत वर्तमान साध्य साधन साधक विलक्षणे त्रये पृष्ठे भाष्यं पश्यन्तु। सकलेतर अतीत भूत अनागत वर्तमान इति अस्माभिः योजनीयं। कृताकृत इत्यनेन वर्तमानं विवक्ष्यते इति पक्षः। कृताकृत इति तु एकयोजनायां कृताकृतात् उपायात् विलक्षणः, कृताकृतात् उपेयात् विलक्षणः इति एका योजना। परन्तु भाष्यानुसारेण तु एवं लभ्यते, कृताकृतशब्दः वर्तमानपरः, कृतमपि नास्ति अकृतमपि नास्ति, वर्तमानदशा। एवञ्च सकल इतर अतीत अनागत वर्तमान साध्यम् एवं तर्हि एवं योजना भाष्यकारस्य इष्टा। भूतात् भव्यात् कृताकृतात् धर्मात् विलक्षणः।
तादृशात् अधर्मात् साध्यात् विलक्षणः तादृशात् अस्मात् विलक्षणः एवञ्च कृताकृतात् भूतात् भव्यात् इति पदत्रयमपि धर्म अधर्म असमर्थशब्दार्थ त्रयस्य विशेषणम् अतीत अनागत वर्तमान साध्य साधन साधक विलक्षणे त्रये पृष्ठे विलक्षणे त्रये पृष्ठे इत्यस्ति विलक्षणे त्रये तत्र विलक्षणं पृष्ठं विलक्षणं किम् विलक्षणम् इत्यनेन ब्रह्मस्वरूपम् उपेतृस्वरूपम् ब्रह्मस्वरूपम् उपासनस्वरूपम् उपेतृस्वरूपञ्च पृष्टम् पश्यतु अधर्मविलक्षणत्वं पृष्टम् तेन ब्रह्मस्वरूपं प्रसिद्ध उपेयविलक्षणत्वं ब्रह्मणि प्रसिद्ध उपायविलक्षणत्वम् उपासने प्रसिद्ध अस्मच्छब्दार्थः प्रसिद्धः साधकः तद्विलक्षणत्वम् उपेतरि प्रसिद्ध त्रय विलक्षणं त्रयं पृष्टम् तत्र समाधानकाले प्रथमतः प्रणवप्रशंसा कृता अत्र अन्यत्र धर्मात् अन्यत्र अधर्मात् इत्यत्र अस्ति किल तत् श्लोकार्थः कठिनः झटिति विस्मर्यते सम्यक् स्थापनीयं हृदये प्रथमतः प्रणवप्रशंसा कर्तव्या प्रणवं प्रशस्य तद्वाच्यं प्राप्यस्वरूपम् तदन्तर्गतं प्राप्तस्वरूपम् वाचकरूपम् उपायं पुनरपि सामान्येन ख्यापयन् प्रणवं तावत् उपदिदेश अत्र पश्यतु प्रणवप्रशंसा कृता प्रणववाच्यः परमात्मा परमात्मनि प्राप्त जीवोऽपि अन्तर्गतः परमात्मनि जीवोऽपि अन्तर्गतः एवं वाचकरूपः यः उपायः प्रणवः वाचकरूपः उपायः सोऽपि सामान्येन उक्तः अनन्तरं प्रणवोपदेशः कृतः तत्र सर्वे वेदाः यत् पदमापनन्ति तत्र पदशब्दस्य पद्यते इति पदं प्राप्यम् इत्यर्थः प्राप्यम् तदेव सर्वे वेदाः यत् पदमापनन्ति इत्यत्र प्राप्यस्वरूपम् उक्तम् तत्र प्राप्ये प्राप्तापि अन्तर्गतः तदन्तर्गतम् इत्यस्य प्राप्ये अन्तर्गतम् इति एकः अर्थः प्रणववाच्यान्तर्गतम् इति अपरार्थः प्रणववाच्यः प्राप्यः तदन्तर्गतः जीवः प्रणवे पार्थरथे च भावयन्तः इत्यस्ति प्रणवः जीववाचकः अपि भवति प्रणववाच्ये परमात्मा एव जीवोऽपि अन्तर्गतः अनन्तरं वाचकरूपम् उपायं पुनरपि सामान्येन ख्यापयन् ओमित्येतत् इत्यस्ति तत्र श्रुतिः सर्वे वेदाः यत्पदमापनन्ति तपागुंसि च सर्वाणि यद्वदन्ति यदिच्छन्तः ब्रह्मचर्यं चरन्ति तत्ते पदं संग्रहेण ब्रवीमि ओमित्येतत् इति तत्र उच्यते सर्वे वेदाः यत्पदमामनन्ति तपागुंसि सर्वाणि च यद्वदन्ति यदिच्छन्तो ब्रह्मचर्यं चरन्ति तत्ते पदं संग्रहेण ब्रवीमि ओमित्येतत् इति एवम् उपदिश्य पुनरपि प्रणवप्रशंसा कृता तत्र प्रथमतः प्रत्यगात्मनः स्वरूपम् उच्यते पूर्वं प्रणवप्रशंसा कृता प्राप्यस्वरूपम् उक्तं प्रणवार्थे एव अन्तर्गतः प्राप्ता च उक्तः अनन्तरं वाचकस्वरूपं यदस्ति उपायस्वरूपं तदपि उक्तं
एतत् सर्वं सामान्येन ख्यापयन् प्रणवोपदेश अत्रैव ख्यापनं वर्तते अस्मिन्नेव श्लोके वर्तते एतदनन्तरं प्राप्तुः प्रत्यगात्मनः स्वरूपम् उच्यते न जायते म्रियते वा विपश्चित् इति तत्ते पदम् इत्यत्र पदशब्दः प्राप्यपद एव वा अथवा ओम् इति पदपदम् तत्ते पदं सङ्ग्रहेण ब्रवीमि तत्ते पदं वाचकम् अत्र उक्तं वाचकरूपं च उपायं पुनरपि सामान्येन ख्यापयन् सर्वे वेदाः यत् पदमापनन्ति तत्र पदं पद्यते इति पदं प्राप्यम् अनन्तरं जीवस्वरूपनिर्णयानन्तरम् अणोरणीयानित्यारभ्य कैत्थावेद यत्र सः इत्यन्तेन विष्णोः स्वरूपम् उपदिशन् मध्ये कैत्थावेद यत्र सः कः इत्थावेद यत्र सः येन प्रकारेण सः यस्मिन् प्रकारे सः स्थितः इत्थं कः वेद इत्यर्थः नायमात्मा प्रवचनेन लभ्यः न मेधया न बहुना श्रुतेन इत्यादिना उपायभूतस्य उपासनस्य भक्तिरूपतामाह एवं किल उक्तमस्ति केवलेन प्रवचनेन मननेन मेधया केवलेन ध्यानेन केवलेन श्रुतेन न लभ्यः यमेव एष प्रणुते तेन लभ्यः इति भक्तिरूपापन्नज्ञानेनैव सा लभ्यते इत्युक्तम् अनन्तरं ऋतं पिबन्तौ इति उपास्यस्य उपासकेन सह अवस्थानम् उक्तं कुतः सूपासत्वार्थम् ऋतं पिबन्तौ सुकृतस्य लोके तत्र उपास्ययोः एकत्र अवस्थानं किमर्थम् उक्तम् एकत्र अवस्थितत्वाद् उपासने सौकर्यं भवति स दूरे न तिष्ठति इत्यभिप्रायः तदनन्तरम् आत्मानं रचिनं विद्धि इत्यारभ्य इत्यादिना दुर्गं पथस्तत् कवयो वेदयन्ते इत्यन्तेन उपासनप्रकारम् उपासीनस्य च वैष्णव परमपदप्राप्तिम् अभिधाय दुर्गं पथः तत् कवयो वदन्ति इति उपासनप्रकारः उक्तः अनन्तरं यः उपासीनः वर्तते तस्य वैष्णव परमपदप्राप्तिः तद्विष्णोः परमं पदम् इत्युक्तं किल तद्विष्णोः परमं पदम् इति तत्र वर्तते अतः त्रयाणामेव अत्र ज्ञेयत्वेन उपन्यासः प्रश्नश्च तस्मात् न इह तान्त्रिकस्य अव्यक्तस्य ग्रहणम् इत्यस्ति अत्र परे त्रयाणाम् इत्यनेन अग्निजीवपरमात्मना इति व्याख्यानं कुर्वन्ति तद्व्याख्यानं श्रुतप्रकाशिकायां विस्तरेण खण्डितं वर्तते महद्वच्च इति अन्तिमं सूत्रम् यथा बुद्धेरात्मा महान् परः इत्यत्र आत्मशब्दसामानाधिकरण्यात् न तन्त्रसिद्धं महत्तत्वं गृह्यते एवम् अव्यक्तमपि आत्मनः परत्वेन अभिधानात् काव्यतन्त्रसिद्धं गृह्यते न काव्यतन्त्रसिद्धं गृह्यते महद्वच्च बुद्धेरात्मा महान् परः इत्यत्र महच्छब्दः वर्तते इदं महत् न तान्त्रिकसिद्धं महत् यतः आत्मशब्दसामानाधिकरण्यं वर्तते आत्मशब्दसामानाधिकरण्यं नाम आत्मशब्देन समानविभक्त्या निर्देशः अथ च तस्मिन् अर्थे निर्देशः आत्मशब्दसामानाधिकरण्यात् न तन्त्रसिद्धं महत्तत्वं गृह्यते एवम् अव्यक्तमपि आत्मनः परत्वेन अभिधानात् तत्र महतः परम् अव्यक्तम् इत्युक्तम् आत्मनः परत्वेन
अव्यक्तस्य अभिधानात् अव्यक्तमपि कापि न तन्त्रसिद्धम् अव्यक्तं नास्ति। अभी तो परत्वे वशीकार्यत्वे परभूतं यत् शरीरं तदेव अत्र उच्यते अव्यक्तशब्देन इति। एतावत्पर्यन्तम् आनुमानिक अधिकरणम् उक्तम्। इतः परं चमसवत् अविशेषात् इति सूत्रम्। अत्र त्रीणि सूत्राणि त्रीण्यपि सिद्धान्तसूत्राण्येव। चमसवत् अविशेषात् इति। अत्रापि तन्त्रसिद्धप्रक्रिया निरस्यते। पूर्वं कार्यं यत् शरीरं तद्वाचकपदस्य रूपके श्रवणात् शरीरं रथमेव तु इति रूपकप्रकरणे कार्यस्य शरीरस्य श्रवणात् अव्यक्तशब्दः शरीरपरः इत्युक्तम्। अव्यक्तशब्दः शरीरं वदति इति कथं ज्ञातम्? रूपणकाले शरीरं रथमेव तु इति तत्स्थाने शरीरमेव गृहीतम् इत्युक्तम्। अत्र तु कार्यवाचिशरीरशब्दः न श्रूयते। अतः अत्र तु कार्यवाचिशरीरशब्दः न श्रूयते इति कृत्वा कारणं प्रधानमेव उच्यते इति शङ्कया सङ्गतिः। अत्रापि तन्त्रसिद्धप्रक्रिया निरस्यते। न ब्रह्मात्मकानां प्रकृतिमहद् अहङ्कारादीनां स्वरूपम्। ब्रह्मात्मकानां प्रकृति महत् अहङ्कारादीनां स्वरूपम् अत्र नोच्यते। अत्र न निरस्यते एवं सत्यम्। ब्रह्मात्मकानां प्रकृति महद् अहङ्कारादीनां स्वरूपं न निरस्यते। कापिलतन्त्रसिद्धप्रक्रिया निरासः एव क्रियते। ब्रह्मात्मकानां प्रतिमहद् अहङ्कारादीनां स्वरूपं न निरस्यते। यतः श्रुतिस्मृतिभ्यां ब्रह्मात्मकानां प्रकृतिमहद् अहङ्कारादीनां प्रतिपादनात्। अत्र मन्त्रिकोपनिषत् वाक्यम् उच्यते, तत्र गर्भोपनिषद् वाक्यमपि उच्यते, अनन्तरं श्वेताश्वतरोपनिषद् वाक्यं विषयवाक्यतया उच्यते, अन्ते दृष्टान्ततया तैत्तिरीय वाक्यमपि उच्यते इति स्थितिः अत्र विषयवाक्येषु। प्रथमतः मन्त्रिकोपनिषद्वाक्यानि उच्यन्ते। विकारजननीम् अज्ञाम् अष्टरूपाम्। तत्र विकारजननी भवति प्रकृतिः। अष्टरूपा भूमिरापो नलो वायु खं मनो बुद्धिरेव च अहङ्कार इति भिन्ना प्रकृतिरष्टधा इति अष्टधा विभक्ताम् अजाम् ध्रुवाम् उत्पत्तिरहिताम् नाशरहिताम् तत्र ध्यायते। परमात्मना संकल्परूपज्ञानेन ज्ञायते। ध्यायते अध्यासिता तेन परमात्मना अध्यासिता अधिष्ठिता भवति। तन्यते प्रेर्यते पुनः परमात्मना तनुविस्तारे धातुः। परमात्मना विस्तार्यते, परमात्मना प्रेर्यते। सूयते पुरुषार्थञ्च तेनैव अधिष्ठिता सती। पुरुषार्थं जगत् सूयते। तत्र पुरुषाणाम् अर्थनीयम् भोगस्थानरूपं भोग्य भोगोपकरणं भोगस्थानरूपं जगत् सूयते। सृजति इत्यर्थः। गौरनाद्यन्तवती गौः अनाद्यन्तवती सा जनित्री भूतभाविनी। गौः अनाद्यन्तवती आद्यन्तवती न आद्यन्तवती न इति अनाद्यन्तवती। प्रथमतः एव नन्यासमासः क्रियते च न विद्यते
आदिः अन्तश्च यस्य सा इति चेत् वती इति न भविष्यति। अतः आद्यन्तवती भिन्ना, आद्यन्तवत् भिन्ना। गौरनाद्यन्तवती सा जनित्री भूतभाविनी, सिता सिता च रक्ता च सर्वकामदुघा विभोः। सा सिता सिता वर्तते। सिता सत्त्वगुणसम्पन्ना, असिता तमोगुणसम्पन्ना, रक्ता च भवति सर्वकामदुघा विभोः। विभोः ईश्वरस्य लीलारसदुग्धी वर्तते। पिबन्त्येनाम् अविषमाम् अविज्ञाताः कुमारकाः। तत्र अविज्ञाताः देहात्मविवेकशून्याः, देहात्मविवेकशून्याः कुमारसदृशाः संसारिणः अविषमाम् सत्त्वरजस्तमो गुणानां वैषम्यावस्थापन्नां येनां पिबन्ति। अविज्ञाताः कुमारकाः अविषमां येनां पिबन्ति। एकस्तु पिबते देवः स्वच्छन्दः अत्र वशानुगाम्। एकस्तु पिबते देवः स्वच्छन्दः अत्र वशानुगाम्। वशानुगाम् यः स्वच्छन्दः वर्तते देवः सः अत्र वशानुगाम् स्ववशे गच्छन्तीं पिबति। ध्यानक्रियाभ्यां भगवान् भुङ्क्ते असौ प्रसभं विभुः। तत्र एकः स्वच्छन्दः देवः स्ववशानुगां पिबते। पिबते नाम तत्र प्रकृतिं तावत् भुङ्क्ते। भुङ्क्ते नाम स्ववशे स्थापयति इत्यर्थः। कर्मफलं भुङ्क्ते इति अर्थः नास्ति। ध्यानक्रियाभ्यां भगवान् भुङ्क्ते। संकल्प ध्यानं संकल्पः, क्रिया सृष्टिव्यापारः, ताभ्यां भगवान् भुङ्क्ते प्रसभं यथेच्छम्। विभुः व्यापकः भगवान्। सर्वसाधारणीं दोग्ध्रीं पीड्यमानां तु यज्वभिः। तत्र यज्वानः इत्यनेन संसारिणः उच्यन्ते। संसारिभिः पीड्यमाना वर्तते प्रकृतिः। यथा दोग्ध्री स्ववत्सैः पीड्यते। दोग्ध्री धेनुः स्ववत्सैः तत्र क्षीरक्षरणार्थं पीड्यते। तद्वत् सर्वसाधारणीं दोग्ध्रीं पीड्यमान यज्वभिः पीड्यमानां प्रसभं विभुः भुङ्क्ते, यथेच्छं भुङ्क्ते। 24 संख्याकम् अव्यक्तं व्यक्तमुच्यते। तत्र 24 संख्याकम् अव्यक्तं व्यक्तमुच्यते। 24 संख्याकं भवति अव्यक्तं। व्यक्तम् अव्यक्तं व्यक्तं च उच्यते। गर्भोपनिषदि अस्ति, मन्त्रिकोपनिषदि इति मया श्रुतम्। इति अत्र प्रकृत्यादीनां स्वरूपम् अभिहितम्। यदात्मकश्चैते प्रकृत्यादयः सः परमपुरुषोऽपि उक्तः। अत्र प्रकृत्यादीनां स्वरूपम् उक्तं, स्पष्टम् उक्तम्। तत्र प्रकृत्यादयः यदात्मकः सः परमपुरुषोऽपि अत्र उक्तः। कुत्र उक्तः? तं षड्विंशकमित्याहुः सप्तविंशवथा परे। तं षड्विंशकम् इत्याहुः। सप्तविंशम् इत्यपि अन्ये वदन्ति। पुरुषं निर्गुणं सांख्यम् अथर्वशिरसो विदुः इति। अपरे अथर्वणिकः अष्टौ प्रकृतयः षोडशविकाराः इत्यधीयते। अस्य अर्थः ज्ञायते किल? तं षड्विंशकमित्याहुः। पंचविंशः जीवात्मा, षड्विंशकः परमात्मा। सप्तविंशवथा परे केचित् षड्विंशपदेन कालं स्वीकृत्य सप्तविंशकम् इत्यनेन अनुवदन्ति। तं षड्विंशकमित्याहुः सप्तविंशमथ अपरे। पुरुषं निर्गुणं सांख्यम्
अथर्वशरसो विदुः अयं पुरुषः निर्गुणः गुणरहितः सांख्यः इत्यस्य निर्गुणः नाम हे गुणरहितः सांख्यः नाम संख्यया गम्यः ज्ञानेन गम्यः अथवा ज्ञानस्वरूपः स्वयं ज्योतिः इति अष्टौ प्रकृतयः षोडशविकाराः अस्य अर्थः ज्ञायते किल तत्र अष्टौ प्रकृतयः षोडशविकाराः तत्र मूलप्रकृतिः अविकृतिः महदाद्याः प्रकृतिविकृतयः सप्त इत्युक्तं किल प्रकृतिविकृतयः महदाद्याः सप्त मूलप्रकृतिः मिलित्वा अष्टौ प्रकृतयः इतराः विकृतयः वर्तन्ते षोडशविकाराः तत्र श्वेताश्वतराश्च एवं प्रकृतिपुरुष ईश्वरस्वरूपम् आमनन्ति श्वेताश्वतराश्च एवं प्रकृतिपुरुष ईश्वरस्वरूपम् आमनन्ति संयुक्तमेतत् क्षरमक्षरं च व्यक्ताव्यक्तं भरते विश्वमीशः अनीशश्चात्मा बध्यते भुक्तभावात् ज्ञात्वा देवं मुच्यते सर्वपाशैः इति संयुक्तमेतत् क्षरमक्षरं च व्यक्ताव्यक्तं भरते विश्वमीशः अनीशश्चात्मा बध्यते भोक्तृभावात् ज्ञात्वा देवं मुच्यते सर्वपाशैः संयुक्तमेतत् क्षरमक्षरं च तत्र क्षरम् अक्षरं च व्यक्तम् अव्यक्तम् एतत् सर्वं भगवान् ईशः धरते विश्वं व्यक्ताव्यक्तरूपं वर्तते क्षराक्षररूपं वर्तते क्षरम् अचेतनम् अक्षरं चेतनम् व्यक्ताव्यक्तम् इत्यनेन तदेव उच्यते अथवा व्यक्ताव्यक्तम् इत्यनेन व्यक्ताव्यक्तम् इत्यनेन तदेव वक्तव्यमिति भाति अवस्थाभेदः संयुक्तमेतत् क्षरमक्षरं च व्यक्ताव्यक्तं भरते विश्वमीशः व्यक्ताव्यक्तं विश्वम् अथवा एवं स्वीकुर्मः तत्र विश्वं जगत् चेतनाचेतना प्रपञ्चः तत्र एतत् क्षरमक्षरं च संयुक्तं वर्तते क्षरम् अक्षरं च संयुक्तम् अक्षरम् इत्यनेन जीवस्वरूपम् क्षरम् इत्यनेन अचेतनम् अमृताक्षरं हरः इति भोक्ता निर्दिश्यते एतद्भयम् व्यक्ताव्यक्तं विश्वम् विश्वं तावत् जगत् व्यक्ताव्यक्तं वर्तते घटपटादिकं व्यक्तं विश्वम् तत्र अव्यक्तमहदादिकं तावत् अव्यक्तं व्यक्ताव्यक्तं विश्वम् ईशते ईशः भरते अनीशश्चात्मा बध्यते भोक्तृभावात् भोक्तृत्वात् अयं बध्यते ज्ञात्वादेवं मुच्यते सर्वपाशैः ज्ञानज्ञौ द्वौ अजौ ईशनीशौ अजाह्येका भोक्तृभोगार्थयुक्ता एका अजा भोक्तुः भोगार्थयुक्ता अनन्तश्चात्मा विश्वरूपो हि अकर्ता त्रयं यदा विन्दते ब्रह्म चैतत् इत्यस्ति एवम् आशयः ज्ञाज्ञौ द्वौ अजौ ईशनीशौ अजाह्येका भोक्तृभोगार्थयुक्ता भोक्तुः भोगार्थं यद् वर्तते तदेव अजा वर्तते अनन्तश्चात्मा विश्वरूपः अनन्तः आत्मा विश्वरूपो हि अकर्ता त्रयं यदा विन्दते ब्रह्म चैतत् एतत् त्रितयं यदा भवति तदानीं ब्रह्म भवति ज्ञाज्ञौ द्वौ अजौ ईशनेषु पुनः वदामि ज्ञाज्ञौ द्वौ अजौ ईशनीशौ अजाह्येका भोक्तृभोगार्थयुक्ता
भोक्तुः जीवस्य भोग प्रयोजन साधिका वर्तते। भोक्तुः जीवस्य भोगार्थयुक्ता भोग प्रयोजन साधिका का भवति अजा का सा प्रकृतिः अनन्तश्चात्मा विश्वरूपो हि अकर्ता विश्वशरीरकस्य परमात्मनः कर्तृत्वं नास्ति। भगवान् अनन्तः विश्वरूपः विश्वशरीरकः सः कर्ता नास्ति। एतत्त्रयं नाम ईशः जीवः अनन्तरं प्रकृतिः त्रयं यदा विन्दते त्रयं यदा परस्परवैलक्षण्येन यदा उपासनेन कश्चित् प्राप्नोति विषयीकरोति तदा ब्रह्ममेतत् ब्रह्म भवति। नपुंसकलिङ्ग ब्रह्ममिति छान्दसंरूपं ब्रह्म ये भवति। ब्रह्मवेद ब्रह्मये भवति इत्युक्ते किल ब्रह्म सदृशो भवति मुक्तो भवति तथा। क्षरं प्रधानम् अमृताक्षरं हरः क्षरात्मानो ईशते देव एकः। अस्य अर्थः स्पष्टः पूर्वे उक्तः। तत्र क्षरं प्रधानम् अमृताक्षरं हरः भोग्यम् आत्मनः भोगार्थं हरतीति हरो जीवः इति। पाराशर्यविजये अत्र हरशब्दः सम्यक् विवृतः। अत्र हरशब्दः देवतान्तरपरः न इति प्रथमभागे। तत्र अमृताक्षरं हरः इति जीवः निर्दिश्यते भोक्ता जीवः निर्दिश्यते भाष्यम्। क्षरात्मानो ईशते देव एकः तस्याभिध्यानात् योजनात् तत्त्वभावात् तस्य अभिध्यानात् अभिध्यानं नाम अभ्यासः आलम्बनसंशीलनं पुनः पुनः अभ्यासः तदेव उच्यते। तस्य अभिध्यानात् तदेव योजनात् अभिध्यानरूपात् योजनात् अभिध्यानात् योजनात् योगात् तत्त्वभावात् तत्त्व आविर्भावात् इत्यर्थवर्णनं कृतम्। अभिध्यानात् योजनात् तत्त्व आविर्भावात् भूयश्च अन्ते विश्वमाया निवृत्ति अन्ते विश्वमायायाः निवृत्तिर्भवति। प्रकृतिसम्बन्धनिवृत्तिः भवति। मायाशब्देन प्रकृति उच्यते। अस्मान् मायी अनन्तरमस्ति छन्दांसि यज्ञते तस्मात् छन्दांसि यज्ञात् क्रतवो व्रतानि भूतं भव्यं यच्च देवा वदन्ति इति वर्तते। छन्दांसि यज्ञात् क्रतवः इति। तत्र छन्दांसि यज्ञाः ऋतवः इत्यस्ति। ऋतवः क्रतवः तत्र क्रतवः इत्यस्ति वा? अस्मिन् पुस्तके ऋतवः इत्यस्य अशुद्धं पाठः अशुद्धं तत्र पाठितम् अशुद्धं पठितम्। तत्र किमस्ति क्रतवः इति किमस्ति किमिति ऋतवः सम्यक् वदतु। एकसंशयः अस्ति। क्रतवः व्रतानि भूतं भव्यं यच्च देवाः वदन्ति अस्मान् माये सृजते विश्वमेतत् तस्मिन् स्थान्यो मायया सन्निरुद्धः। इदं तु प्रसिद्धम्। मायां तु प्रकृतिं विद्यात् मायं तु महेश्वरं तस्यावयवभूतेस्तु व्याप्तं सर्वमिदं जगत् तस्य अवयवभूतेस्तु व्याप्तं सर्वमिदं जगत् इति। तथा उत्तरत्रापि प्रधानक्षेत्रज्ञबुद्धिगुणेशः संसारमोक्षस्थितिबन्धहेतुः प्रधानक्षेत्रज्ञपतिः गुणेशः प्रधानं क्षेत्रज्ञः
तयोः पति गुणेश सत्त्वरजस्तमो गुणानां नियन्ता संसार मोक्ष स्थितिभक्त हेतुः इति स्मृतिरपि वर्तते। प्रकृतिं पुरुषं चैव विध्यनादि उभावपि विकाराश्च गुणाश्चैव विद्धि प्रकृतिसम्भवान्। कार्यकारणकर्तृत्वे हेतु प्रकृतिरुच्यते। पुरुष सुख दुःखानां भोक्तृत्वे हेतुरुच्यते। कार्यकारणकर्तृत्वे हेतुः प्रकृतिरुच्यते। कार्यकारणकर्तृत्वे गीतावाक्यमिदं कार्यकारणकर्तृत्वे तत्र कार्याणां यत् कारणम् अथवा कार्याणां कारणानां च कर्तृत्वे हेतुः प्रकृतिः भवति। एवमस्ति वा अत्र इदं वाक्यम् अन्यत्रापि आगतम्। कार्यं शरीरं कारणानि ज्ञानकर्मात्मकानि समनस्कानि इन्द्रियाणि तेषां क्रियाकारित्वे पुरुषाधिष्ठिता प्रकृतिरेव हेतुः इति गीताभाष्यम्। अतः कार्यकारणकर्तृत्वे इत्यस्य यथाश्रुतार्थवर्णनम् अस्माभिः न कर्तव्यम्। कार्यं शरीरं कार्यं तस्य कार्यं करणञ्च विद्यते इत्यत्र कार्यशब्दः शरीरपरतया व्याख्यातः किल तद्वत् अत्रापि कार्यं शरीरम्। कारणशब्दस्य ज्ञानकर्मात्मकानि समनस्कानि इन्द्रियाणि तेषां क्रियाकारित्वे पुरुषाधिष्ठिता प्रकृतिरेव हेतुः। पुरुषाधिष्ठित क्षेत्राकारपरिणत प्रकृत्याश्रया भोगसाधनभूता क्रिया इत्यर्थः। भाष्यकारैः एव भाष्यम्। अत्र त्रयोदशाध्याये मया पूर्वम् उक्तं किल विशोध्यन्ते शब्देन इन्द्रियाणि विधीतानि पुरुषसुखदुःखानां भोक्तृत्वे हेतुरुच्यते इत्युक्तम्। सुखदुःखानां भोक्तृत्वे पुरुषः कारणम्। पुरुषः प्रकृतिस्थोऽपि भुङ्क्ते प्रकृतिजान् गुणान्। कारणं गुणसङ्गोऽस्य सदसद्योनि जन्मसु सत् असत् योनि जन्मसु कारणं किम्? अस्य तादृशजन्मसु कारणं किं? गुणसङ्गः। पुरुषः प्रकृतिस्थोऽपि भुङ्क्ते प्रकृतिजान् गुणान्। प्रकृतिस्थोऽपि पुरुषः प्रकृतिजान् गुणान् भुङ्क्ते। सत्त्वं रजस्तमेति गुणाः प्रकृतिसम्भवा निबध्नन्ति महाबाहो देहे देहिनम् अव्ययम् नित्यं स्वतः अविकारम् इमं पुरुषं देहे इमे गुणाः निबध्नन्ति। तथा सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकां कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यहम्। प्रकृतिं स्वाम् अधिष्ठाय विसृजामि पुनः पुनः। अत्र प्रकृतिं स्वाम् इत्यस्य स्वभावम् इत्यर्थः। स्वां प्रकृतिं स्वस्वभावम् अधिष्ठाय अहं विसृजामि। भूतग्रामम् इमं कृत्रम् अवशम् प्रकृतेर्वशात् इति अन्वयः ज्ञायते वा? सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकां प्रकृतिं यान्ति विसृजामि पुनः पुनः इत्यस्ति किल। तत्र एवं भाष्यम्। स्वकीयां विचित्र परिणामिनीं प्रकृतिम् अवष्टभ्य। अत्र प्रकृतिं स्वाम् अवष्टभ्य विसृजामि पुनः पुनः इत्यत्र प्रकृतिशब्दः स्वभावपरः नास्ति। अत्र प्रकृतिशब्दः
विचित्र परिणामिनीं प्रकृतिम् अवष्टभ्य अर्थधा परिणमय्य पुनः पुनः देवदरीयं मनुष्य स्थावरात्मकं भूतग्रामं मदीयायाः मोहिन्याः गुणमय्याः प्रकृतेः वशात् अवशं पुनः पुनः काले काले विसृजामि। सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकाम् इत्यस्ति। सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकाम् इत्यस्ति किल। तत्र मामिकां मच्छरीरभूतां प्रकृतिं यान्ति इति अर्थवर्णनं कृतम्। कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यहम् इदं तु स्पष्टम्। राक्षसं तपसि लीयते इत्यादिकमस्ति किल, सा श्रुतिः अत्र उपात्ता भगवता गीताभाष्ये। प्रकृतिं स्वाम् अवष्टभ्य विसृजामि पुनः पुनः भूतग्रामम् इमं कृत्स्नम् अवशं प्रकृतेर्वशादित्यस्य व्याख्यानम् स्वकीयां विचित्रपरिणामिनीं प्रकृतिम् अवष्टभ्य इमं भूतग्रामम् इमं चतुर्विधं देवतरीयं मनुष्य स्थावरात्मकं भूतग्रामम् मदीयया मोहिन्या गुणमय्याः प्रकृतेः वशात् अवशं पुनः पुनः विसृजामि काले काले विसृजामि इति। एवं मयाध्यक्षेण प्रकृतिः सूयते सचराचरम् इति। मया अध्यक्षेण इति मया ईक्षिता सचराचरं सूयते इयं प्रकृतिः। मदीया प्रकृतिः मयाध्यक्षेण प्रकृतिः सूयते सचराचरम्। हेतुना अनेन कौन्तेय जगद्धि परिवर्तते इति पाठः। जगद्विपरिवर्तते इति पाठः अत्र वर्तते। जगद्धि परिवर्तते इति पाठः युक्तः। ब्रह्मात्मकत्वेन काबिलतन्त्रसिद्धा प्रकृत्यादयः निरस्यन्ते। अत्र प्रतिज्ञा का कृता, अत्रापि तन्त्रसिद्धा प्रक्रिया निरस्यते इति प्रतिज्ञा कृता। तस्मात् अब्रह्मात्मकत्वेन काबिलतन्त्रसिद्धा प्रकृत्यादयः निरस्यन्ते इति समापनं कृतम्।